महागणाधिपतये नमः। प्रार्थननमस्कारान् समर्पयामि। कृष्णाय गणदक्षे गणाचार्य गोविन्दाय नमो नमः। कलिकाराधनकलिके फलके सर्वाक्षरे मध्यस्या कलदस्यं हेतुकण्ठैर्प्रथमः कृतः मूलेन प्रस्थनो ब्रह्मा मुख्येन अक्षणाः स्मृताः सौदागराः सर्वे श्रीपादपत्रा श्रीरोगी सर्वे स्वामेनोऽस्य धर्मणः अङ्गैश्चितहिताः सर्वे कृताः कृताः आकर्ते एतदात्मविश्वेषु सिद्ध्यते वैर्यज्ञेषु वर्तते आपो वायुः सर्वं विश्वा भूतान्यापः प्राणापाः वृषभः पूर्णमापो प्रथमाः सम्राटापो पुराणात्सन्दाख्या भोज्योतिख्या भोजोख्या पश्चिमाः सर्वा वेदाः भोभोर्भवत्सवराभोर् गङ्गे द्विजमनेतीव गोदासरस्वती धर्मदेशकारे विग्रहेऽस्मिन् गुरु कावेरीपुरवसादिष्टवेणीरोगमि भागीरथी विख्याता गङ्गास्मृतिः आयान्तु श्री कृष्णपरमात्मनः स्वामिनः पूजार्थं त्रिदक्षयकारकाः कलशोदकेन पूजाद्रव्याणि सम्प्रोक्ष्य ओम कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्वे जनाशाय गोविन्दाय नमो नमः। कृष्णं नारायणं कृष्णं राघवं मधुसूदनं हरिं नरहरिं रामं गोविन्दं दधिवामनं साङ्गतपरिवारा श्रीकृष्णपरमात्मनः ध्यायामि। ओम नारायणं कृष्णं राघवं मधुसूदनं हरिं नरहरिं रामं गोविन्दं दधिवामनं साङ्गतपरिवार श्रीकृष्णपरमात्मनः आवाहयामि। नारायणं कृष्णं राघवं मधुसूदनं हरिं नरहरिं रामं गोविन्दं दधिवामनं साङ्गतपरिवार श्रीकृष्णपरमात्मनः नवरत्नखण्डहेम सिंहासनं समर्पयामि। नारायणं कृष्णं राघवं मधुसूदनं हरिं नरहरिं रामं गोविन्दं दधिवामनं साङ्गतपरिवार श्रीकृष्णपरमात्मनः पादयोः पाद्यं समर्पयामि। नारायणं कृष्णं राघवं मधुसूदनं हरिं नरहरिं रामं गोविन्दं दधिवामनं साङ्गतपरिवार श्रीकृष्णपरमात्मनः हस्तयोरर्घ्यं समर्पयामि। नारायणं कृष्णं राघवं मधुसूदनं हरिं नरहरिं रामं गोविन्दं दधिवामनं साङ्गतपरिवार श्रीकृष्णपरमात्मनः मुखे शुद्ध आचमनीयं समर्पयामि स्नापयामि। ॐ आप्यायस्वसुते सुते विश्ववस्लोमविष्णियम् अभाभाजस्य संगते आप्यायस्वमनिन्दमसोमविश्वाभिर्दूतिभिः भवानस्तप्रथस्तमः संसेवयां सगमयं समाजास्तं वृष्णियान्यभिमानिषः आप्यायमानो अमृताय सोमदिविश्रभागस्य स्तनानि दिष्वा सत्योजातुपद्यामि सत्योजाताय वै नमो नमः। भवे भवेनानि भवे भवत्वमान् भवोद्भवाय नमः। वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकर्णाय नमो बलाय नमो बलप्रमथनाय नमः सर्वभूतनमनाय नमो मनोन्मनाय नमः। अघोरेभ्यो कठोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वसर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः। तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात्। ईशानः सर्वविद्यानामीश्वरः सर्वभूतानां ब्रह्मादिर्ब्रह्मणोऽधिर्ब्रह्मा शिवो मे अस्तु सदा शिवो शम्भवे नमः। ॐ नमो भगवते रुद्राय ॐ नमस्ते रुद्रमञ्जवपुरोदविषवे नमः। नमस्ते सुधन्वने बाहुभ्यां नमः। या हरिः शिवतमा शिवं प्रभोपते नमो शिवाचरज्ञाय हृदया या ते रुद्रशिवा तदोरघो नामानुराजिनी अयानस्तमभाषन्तमयागिरिहन्ताधिकाकटीः या विषङ्गिरिहन्तहस्ते विभस्यस्तवे शिवाङ्गिरिकृताङ्गुरमाहिपूते पुरुषं जगतो शिवेन उददात्वागिरिचाध्यावदामसि विधानः सर्वमित्यगदयक्ष्मको समनात्मजो मध्यभोजननिभक्ता प्रथमो दैव्योऽभिषको
अनेकस्य सर्वान् निर्भयन् सर्वान् जयातकान्यः अतो यत्ताम्रो अर्धमरुद्धस्समङ्गलः ये देवागो रुद्राभितोरिष्टः सहस्रलोमीशाकुमेरहीमहे ततो यो वदस्मतिरीश्रीमोऽग्रोहितः सुतैरुद्रोपादृशन्दृशन्दृशः सुतैरं विश्वाभूतामिदृष्टो वृढयात्नः नमो अश्वलीयश्रीवाय सहस्राक्षाय वीडिते अथो ये अद्य तत्त्वामोहं तेभ्यो नमः प्रमुच्य धन्मरस्वभयोरात्रियोऽस्याम् व्याप्तदेहस्तगिनवत्परातापगमोपमा नवदस्य धनुष्पदो सहस्राक्षते वीर्यवीर्याणां प्रकाशिवो सुमना भव नित्यं धनस्ववर्तिनो विजयो बाणवाकुर्भुमा हरे जन्मस्येषमहापुरस्य पैकेट बार भैया पैकेट बार भैया ओरिजिनल पाल आउ पाले बॉस नमस्ते अस्वाय भायानाय विष्णवे भाग्यामते नमो बाहुभ्यां तदभन्दले परिधे धन्मनो हेतिरस्मान् गृणस्य विष्णुनः अथो यदि शशिस्तवादे अस्मन्यते हितम् नमस्ते अस्तु भगवन्नस्मे स्वराय महादेवाय श्रियप्रकाय त्रिपुरान्तकाय त्रिकार्तिकाराय कालाग्ररुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः नमो हिरण्यवाहवे तेनान्येभ्याञ्जपदये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पदये नमो नमः स्वस्मिञ्जराय श्रीमते पदये नमो नमः भैषाय विद्याधरेन्नानां पदये नमो नमो हरिकेशायोपवीतने पुष्टानां पदये नमो नमो भवत्यहे कीलिकां पदये नमो नमो रुद्राय काले पदये नमो नमः दूताय हत्याय वनानां पदये नमो नमो रोहिताय पदये पुष्टानां पदये नमो नमो मन्त्रणे माण्याय कक्षानां पदये नमो नमो भवन्तये वारवत्कृताय उदतीनां पदये नमो नमः आक्रन्दयते वत्तीनां पदये नमो नमः कृष्णवीराय नागवेदस्वनां पदये नमः नमः सहमानाय विद्याधर आर्याधिवीनां पदये नमो नमः कृपाय विशिङ्गिने सेनानां पदये नमो नमो निशिङ्गिने विशिवने तत्कराणां पदये नमो नमो मुञ्चते परिमुञ्चते सायूनां पदये नमो వాళ్ళిద్దరు కూడా చేశారు पदये नमो नमः प्रकाभिभ्यो दिखागोत्यावस्तुनां पदये नमो नमो नमभ्यो लक्ष्मीधरभ्यः पदये नमो नमो श्रीहरे पुरुषाणां पदये नमो नमः ईशमग्नादस्ताभिभ्यः नमो नमो नमः आत्मकालेभ्यः प्रतिदधानेभ्यः नमो नमः आयुष्यभ्यः नमो नमो नित्यभ्यः नमो नमो नमः आदीनेभ्यः यामेभ्यः नमो नमो नमः भवभ्यो जाग्रभ्यः नमो नमो नमः कृष्णभ्यो भारभ्यः नमो नमो नमः सदाभ्यः सदाभ्यः नमो नमो नमः अश्वेभ्यो सर्वेभ्यः नमो శంకరుట్లో చేసాము नमः आज्ञात्रीभ्यः नमो नमो नमः गणाभ्यः नमो हरिभ्यः नमो नमो नमः वत्सेभ्यो वृषभेभ्यः नमो नमो नमः व्रातेभ्यो व्रातपतिभ्यः नमो नमो नमः गणेभ्यो गणपतिभ्यः नमो नमो नमः विरूपेभ्यो विश्वरूपेभ्यः नमो नमो नमः महभ्यः नमो नमो श्रीभ्यो नमो नमो तेभ्यो गणपतिभ्यः नमो नमो नमः सेनाभ्यः नमो नमो नमः ग्रहीतृभ्यः नमो नमो नमः सख्यभ्यो अर्थकारेभ्यः नमो नमो नमः कुलालेभ्यः कर्मारे नमो नमो नमः पुण्यज्ञेभ्यो विषादेभ्यः नमो नमो नमः ईश्वरभ्यो नमो नमो नमः गणेभ्यः नमो नमो नमः सर्वदेवताभ्यः नमो नमः नमो भवाय जगदाय नमः सर्वाय नमः कमलये नमो नीलग्रीवाय श्रीकण्ठाय नमः कवत्रे निर्महेशाय नमः सहस्राक्षाय नमो गिरिशाय नमः नमो वेङ्कटनाय जयशमने नमो कृष्णाय नमः नमो कमले नमः शीले नमो बुद्धाय नमः नमो प्रियाय प्रथमाय नमः आनवेदाय नमः शीघ्राय शीघ्राय नमः पूर्व्याय अन्याय नमः प्रोज्याय दीप्याय ज्येष्ठाय निष्ठाय नमः पूर्वजाय दारवजाय नमः मध्यमाय दारवैहाय नमो धन्याय बुद्धियाय नमः सौख्याय नमः नमो याम्याय क्षेम्याय नमो धन्याय कल्याय नमः सौख्याय आज्ञाय अन्याय सत्याय नमः समाय नमः अभिजनाय दारवजाय दारवजाय नमो ब्रह्मणे नमो रुद्रे नमो बीजने नमो विनाशाय नमो दुर्गाय अन्याय नमो ब्रह्मणे नमो विनाशाय नमो दूताय कलिकाय नमो विघ्ने नमो दीक्षे नमो काय धन्वने नमः प्रत्याय नमः भाग्याय नीत्याय नमः स्तोत्याय नमः नमो
नमः सोमाय कविताय नमः साम्बाय नारायणाय नमः शंकाय नमः उग्राय भीमाय नमः अग्रेधाय नूनेधाय नमः हन्वे हनीयते नमः वृक्षेभ्यो हरिकेशेभ्यो नमः साराय नमः शंभवे नमः योगवे नमः शिवाय नमः शिवाय नमः कीर्त्याय पूज्याय नमः भाग्याय भाग्याय नमः प्रसन्नाय ज्योत्सनाय नमः भाग्याय भाग्याय नमः सत्याय प्रेम्याय नमः सिद्ध्याय प्रभात्याय नमः यज्ञाय प्रवक्ताय नमः किरोधिराय क्षेनाय नमः वर्धनाय नमः नमः नमो गोष्ठ्याय सत्याय नमः सत्याय केत्याय नमः काशाय श्रेष्ठाय नमः सर्वज्ञाय नमेत्याय नमः पार्वत्याय नमस्त्याय नमः सत्याय हरियाय नमो लोक्याय लोक्याय नमः भूत्याय भूत्याय नमः पर्याय नमः परमजज्ञाय नमः परमाणाय हरे नमः आख्यते प्रख्यते नमः मक्खिरेभ्यो देवानामो हवयेभ्यो नमः क्षीणकेभ्यो नमः निम्मकेभ्यो नमः आनिर्हतेभ्यो नमः आनीमकेभ्यः ग्रामे अन्धतत्परे दरिद्रण्डीर्णोहिता येषां पुरुषाणामेषां पशूनां माधेर्मानोमो एषां किञ्चनामतो यादेर्न शिवादनो शिवा विश्वाहभेषजी शिवारुद्रस्य भेषजी निजानो मृगजीवते शिवागोरुद्राय नमते कपर्तिने क्षयित्रीराय प्रभरामहे मणिं यथा नष्टमदर्गपरे जगत्परे विश्वं पुष्कङ्ग्रामे अस्मिन्मनातरं प्रदानोर्जोगुणो वैश्वभिक्षयित्रीराय नमता विधेमते यच्छञ्जयो सुन्दराय देवतास्य प्रवर्धप्रीकौ मानो महान्तर्तमानोर्धकम्मानक्षन्तर्तमानमुक्षितं मानोवधीष्ठितरन्मोदमातरं प्रियामानस्तनुमोर्द्रदीरिषः मानस्थोकेतन जयमान आयुषमानो कोशमानो अश्वेशदीरिषः वीरान्मानोर्प्रभावितावधीरः विष्णुर्नोर्मता विधेमते आरात्ते गोब्धमनपूर्णशक्ते क्षयत्वेनाय सुन्नमस्वेते अस्तु रक्षाजनो अभिन्देव प्रोक्तिधानस्तन्मयच्छद्वग्रः आह सहिष्णुलिङ्गत्तदरञ्जवान् मगन्न हेमोपहत्तमुग्रम् वृणाचरित्रेरुत्रस्तवानो अन्यन्ते अस्मन्निव पन्तसेना आह परिणोर्ग्रस्य हेमवर्णत्वरद्वैषस्य धर्मजरखायोः अवस्थिराक्षरभ्यस्तरुष्टुवीरस्तोकाय जनयाय एतस्तमजवर्मशिवामस्तुमनाभवा प्रवयवक्षाय सुधाय कृष्णमदालमालग्नपदागिनि श्रीकृष्णजगोहितमस्ते भगवः यास्ते सहस्रको हेतयोन्यमस्मन्निव पन्तताः सहस्राय सहस्रधामाहोत्तम हेतयः स्वासानीशानो भगवः पराजीनाथाग्नि सहस्राय सहस्रशोजयस्वादिभूम्याः देवभूताश्रयोन्मे कृष्णान्महि अस्तुमहत्यर्भवेन्द्ररिक्षे भवाति नीलग्रीवाश्रिकण्ठाः सर्वाः क्षमाधराः नीलग्रीवाश्रिकण्ठाः उपस्कृताः ये वृक्षेः वसुविञ्जरानीलग्रीवाग्नोहिताः ये भूतानामयमयामिकार्षिणः ये सर्वभोजनानो ये प्रधानमधरक्षयैरभृतायज्ञः ये वीर्थानि प्रचण्डसकानन्दोमशङ्किणः य एतानन्दप्रभोजागोसविशोष्टानकृष्णे एषागोसहस्रयोजनेन नमोर्तेभ्यो ये पृथिव्याङ्गे नरिक्षे दिव्येषामन्नम्बातो वर्षभ्यवस्तेभ्यो दशप्रातीर्थदक्षिणादशप्रदीतीर्थशोदीतीर्थशोर्पास्तेभ्यो यस्तनोद्वेष्टितं गोजम्भे दधामि प्रियम्बकञ्यजामहे सकण्ठिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुखे जमामृतादु यो रुद्रो अस्तौ यो अस्तय ओषधीषु यो रुद्रो विश्वाभुवनावेश तस्मै रुद्राय नमो अस्तु तमुष्टिहयस्विषस्तु धन्वायो विश्वस्य क्षयिर्भेषजस्य यक्ष्वा महेशौ मनसाय रुद्रं नमो भर्देवमसुरन्दवस्य अयं मे हस्तो भगवान् अयं मे भगवत्तरः अयं मे विश्वभे एष जोऽयं शिवाभिमर्षणः येने सहस्रमयितं वाचा मृत्याय हस्तवे तान् यज्ञस्य मायया सर्वानवयजामहे मृत्यवे स्वाहा प्राणानां ग्रन्थरसरुद्रोमान् तेनान्नेनाप्यायस्व नमो रुद्राय विष्णवे मृत्युर्मे पाहि सदा शिवो अष्टमे ज्यातिष्टमे नमस्तमे प्राणस्तमे वातस्तमे व्यावस्तमे षष्टमे चित्तञ्जमे आधीरिञ्जमे वाक्यमे नमस्तमे चक्षुस्तमे श्रोत्रञ्जमे नक्षत्रमे बलन्द्रमोदस्तमे सहस्रमायुष्टमे राजम आत्माजमे तनोस्तमे कर्मजमे कर्मकमेऽङ्गान्यमे स्थानजमे परोगोहजमे शरीराणि च मे ओम विष्णुनारायणं कृष्णं माधवं मधुसूदनं हरिं हरिं रामं गोविन्दं कृष्णरामं
समर्पयामि ओम केशवाय नमः ओम नारायणाय नमः ओम माधवाय नमः ओम गोविन्दाय नमः ओम विष्णवे नमः ओम त्रिविक्रमाय नमः ओम वामनाय नमः ओम श्रीधराय नमः ओम हृषिकेशाय नमः ओम पद्मनाभाय नमः ओम दामोदराय नमः ओम संकर्षणाय नमः ओम वासुदेवाय नमः ओम प्रद्युम्नाय नमः ओम पुरुषोत्तमाय नमः ओम शिवाय नमः ओम नारसिंहाय नमः ओम शिवाय नमः ओम जनार्दनाय नमः ओम उपेन्द्राय नमः ओम हरये नमः ओम श्रीकृष्णाय नमः ओम श्रीकृष्ण परब्रह्मणे नमो नमः ओम वनस्पत्यर्थवैर्दिव्यैर्नानागन्धैः आघ्रेयः सर्वदेवानां धूपोऽयं प्रतिगृह्यताम् साङ्गसपरिवार श्रीकृष्णपरमात्मनः धूपमाघ्रापयामि साक्षात् स्थापितप्रत्यक्षदीपं दर्शयामि धूपदीपान्ते शुद्धाचमनीयं समर्पयामि नैवेद्यम् अमृतमस्तु अमृतोपस्तरणमसि साङ्गसपरिवार श्रीकृष्णपरमात्मनः यथाभागम् अमृतपदार्थसहित नारिकेलफलं निवेदयामि ओम प्राणाय स्वाहा ओम बाणाय स्वाहा ओम ज्ञानाय स्वाहा ओम उदानाय स्वाहा ओम समानाय स्वाहा ब्रह्मणे स्वाहा मध्ये मध्ये उदकपानीं समर्पयामि अमृताधारमसि खरापं समर्पयामि पतये हर हर महादेव हर ఏడుకొండలవాడ వెంకటరమణ గోవింద గోవింద మంత్రపుష్పం ఓం विष्णोर्राटमसि विष्णोः पृष्ठमसि विष्णोस्यत्रेस्थो विष्णोस्योरसि विष्णोर्ध्रुवमसि वैष्णवमसि विष्णवे त्वा इदं विष्णुर्विचक्रमे त्रेधा न दधे पदं समूढमस्य पादुसुरे कृष्णाय वासुदेवाय हरये परमात्मने प्रणतः क्लेशनाशाय गोविन्दाय नमो नमः साङ्गसपरिवार देवाय धीमहि तन्नो विष्णुः प्रचोदयात् साङ्गसपरिवार श्रीकृष्णपरमात्मनः आत्मनः दिव्यपादारविन्दयोः वेदोक्तं सुवर्णदिव्यमन्त्रपुष्पाक्षतान् समर्पयामि यानि कानि च पापानि जन्मान् प्रकृतानि च तानि तानि प्रणश्यन्ति प्रदक्षिणपदे पदे पापोऽहं पापकर्माहं पापात्मा पापसम्भवः त्राहि मां कृपया देव शरणागतवत्सलान्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्ष रक्ष जनार्दना आत्मप्रदक्षिणपूर्वक साष्टाङ्गनमस्कारं समर्पयामि पुरसा कृष्ण्या मनसा वचसा तथा अभ्याङ्कराभ्यां कर्णाभ्यां प्रणामोऽष्टाङ्ग उच्यते श्री साङ्गसपरिवार श्रीकृष्णपरमात्मनः आत्मप्रदक्षिणपूर्वक साष्टाङ्गनमस्कारं समर्पयामि करिष्ये छत्रमाच्छादयामि चामरं वीजयामि नृत्यं दर्शयामि गीतं श्रावयामि दर्पणं दर्शयामि वाद्यं घोषयामि आन्दोलिकामारोहयामि अश्वानारोहयामि गजानारोहयामि सिंहानारोहयामि व्याघ्रानारोहयामि समस्तविध सर्वराजोपचार देवोपचार शक्योपचार भक्त्योपचार पूजां समर्पयामि यस्य स्मृत्यात् नामोक्तिर्वः पूजाक्रियादिशोऽन्योनो सम्पूर्णधान्याद सत्या वन्दे तमच्युतं मन्त्रहीनं क्रियाहीनं भक्तिहीनं जनार्दनाय यत्पूजितं मया देव परिपूर्णं तदस्तुते अनया ध्यानावाहनादिषोडशोपचार पूजया भगवान् सर्वात्मकः साङ्गसपरिवार श्रीकृष्णपरमात्मनः पादारविन्दार्पणमस्तु एतत्फलं परमेश्वरार्पणमस्तु सर्वेषां भक्तजनानाम् आयुष्याभिवृद्धिरस्तु श्रीकृष्णदेवता प्रसादसिद्धिरस्तु अनेन श्रीकृष्णपरमात्मनः अनुग्रहेण भारत प्रधानमन्त्रिणः श्री नरेन्द्र दामोदरदास मोदी नामधेयस्य सर्वतः विजयाभिवृद्धिरस्तु दिग्विजयसिद्धिरस्तु समस्त सन्मङ्गलानि सन्तु शत्रूणां पराजयसिद्धिरस्तु ఈరోజు గీతా జయంతి సందర్భంగా
గంగా పార్వతీ సమేత వసంతమల్లికార్జున స్వామి బ్రాహ్మణ వీధిలో వేంచేసినటువంటి బుద్ధవారుగుడు అనేటువంటి దేవస్థానంలో నిర్మితమైనటువంటి శ్రీకృష్ణ మందిరంలో శ్రీకృష్ణుడికి అభిషేకము చేసి స్వామి యొక్క అనుగ్రహాన్ని పొందడానికి ఆ స్వామి యొక్క అనుగ్రహం ద్వారా మోడీ గారికి సర్వత్రా విజయప్రాప్తికై ఆ కృష్ణ భగవాన్ని ప్రార్థిస్తున్నాం. శ్రీకృష్ణ అర్పణమస్తు.